सामसु सम्प्रगीतम् प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषाम् च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलम् सर्वजनैश्च पूजितम् ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकालाद्यमनादिरूपम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरम् जनानाम् यत्कालकल्पक्षयकारणम् च पुनातु मां तत्सवितुर्वरेण्यम्।